कंसोऽथ नारदगिराव्रजवासिनं त्वाम् आकर्ण्यदीर्णहृदय सहि गान्धिनेयम् आहूय कार्मुकमखच्छलतो भवन्तम् आनेतुमेनम् अहिनाथशायिन् अक्रूर एष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षममना क्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुम् उद्यतस्त्वाम् आनन्दभारम् अतिभूरितरं बभार सोऽयं रथेन सुकृती भवतो निवासम् गच्छन् मनोरथगणां त्वयि धार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवम् सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात् द्रक्ष्यामि वेतशतगीतगदिं पुमांसम् स्प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयम् किं वक्ष्यते स खलु मां क्वनु वीक्षितस्यात् इत्थं निनाय स भवन्मयमेव मार्गम् भूय क्रमात् अभिविशन् भवदङ्घ्रिपूतम् वृन्दावनं हरविरिञ्जसुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं दशान्तरम् अवाप न पङ्कजाक्ष पश्यन् अवन्दत भवत् विहृतिस्थलानि पांसुष्ववेष्टदभवच्चरणाङ्गितेषु किं ब्रूमहे बहुजना हि तदापि जाता एवं तु भक्तितरला विरला परात्मन् सायं स गोपभवनानि भवच्चरित्र गीतामृत प्रसृत कर्णरसायनानि पश्यन् प्रमोदसरितेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिम् अन्वयासीत् तावद्ददर्श पशुदोहविलोकलोलम् भक्तोत्तमागतिमिव प्रतिपालयन्तम् भूमन् भवन्तमयम् अग्रजवन्तमन्तः ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्तम्।